आशयः। ॐ विष्णुर विष्णुर विष्णुः नमः परमात्मने परम पुरुषोत्तमाय अद्य ब्रह्मणोहनि द्वितीय पौरार्धे झारखंड नामके प्रदेश अंतर्गते जमशेदपुर पूर्व सिंह मकर राशि स्थिते बुधे मिथुन राशि स्थिते देवगुरौ आत्मनः सपरिवारस्य सर्वविध कल्याण प्राप्ति हेतवे द्वारा सहस्र अर्चना वयं सर्वे मिलित्वा करिष्यामहे। सामने व्यालालगण्डस्थलं दण्डाघातपिदारिदारिरुधिरैः सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदां कामदाम्। अमीश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ शम्भवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महासुराय नमः। ॐ राजभैराय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुतमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ श्रेष्ठाय नमः। ॐ शरणाय नमः। ॐ सर्वणे नमः। ॐ विश्वरतसे नमः। ॐ प्रजाभवाय नमः। ॐ हरे नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। सिद्धाय नमः। ॐ वृषाकवये नमः। ॐ अम्बयात्मने नमः। ॐ सर्वगमनेश्वराय नमः। ॐ वसवे नमः। ॐ वसमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ असमताय नमः। ॐ शमाय नमः। नमः। ॐ शाकृते नमः। ॐ रुद्राय नमः। ॐ बहुशिरसे नमः। ॐ बभ्रवे नमः। ॐ विष्णुयोनये नमः। ॐ सुदुर्गे नमः। दक्षाय नमः। ॐ प्रादक्षाय नमः। ॐ भ्रमादक्षाय नमः। ॐ गदाधराय नमः। ॐ चतुराधने नमः। ॐ चतुर्भुजाय नमः। ॐ चतुर्षाय नमः। ॐ चतुर्भुजाय नमः। ॐ भैष्णवे नमः। नमः। ॐ मधवे नमः। ॐ रुद्राय नमः। ॐ महामायाय नमः। ॐ मोसहाय नमः। ॐ महाबलाय नमः। ॐ महाबुधे नमः। ॐ महाबलियाय नमः। ॐ महासत्ये नमः। ॐ महादेवे नमः। ॐ वल्लसुभे नमः। ॐ श्रीमदे नमः। ॐ मयात्मने नमः। महादर्शे नमः। ॐ महेश्वासाय नमः। ॐ महीभर्तये नमः। ॐ भानवे नमः। ॐ शशबिन्दवे नमः। ॐ सुरेश्वराय नमः। ॐ औषधाय नमः। ॐ जगतः सेतवे नमः। ॐ चन्द्रपराक्रमाय नमः। ॐ भूतभर्वनाथाय नमः। ॐ पवनाय नमः। ॐ पावनाय नमः। ॐ अनलाय नमः। ॐ कामघने नमः। ॐ कामकृते नमः। ॐ कान्ताय नमः। ॐ कामाय नमः। ॐ हिरण्यनाभाय नमः। ॐ श्रवसे नमः। ॐ पद्मनाभाय नमः। ॐ प्रजापते नमः। ॐ मूर्तये नमः। ॐ सर्वऋषे नमः। ॐ सिंहाय नमः। ॐ सम्भ्राते नमः। ॐ सुनीपते नमः। ॐ स्थिराय नमः। ॐ वजाय नमः। ॐ दुर्वसराय नमः। ॐ शास्त्रे नमः। ॐ सुदात्रे नमः। ॐ सुरारिणे नमः। ॐ गुरवे नमः। ॐ गुरुतमाय नमः। ॐ रामे नमः। ॐ सहस्रमूर्धे नमः। ॐ विश्वात्मने नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ आवर्तनाय नमः। ॐ अमृताधने नमः। ॐ संभृताय नमः। ॐ संभृताय नमः। ॐ महासमर्थाय नमः। ॐ वहने नमः। ॐ मनिलाय नमः। ॐ धरणीधराय नमः। ॐ सुप्रसादाय नमः। ॐ प्रसन्नात्मने नमः। ॐ विश्वदर्शे नमः। ॐ विश्वभुजे नमः। ॐ विभवे नमः। ॐ सतर्थे नमः। ॐ सतराय नमः। ॐ वासवार्याय नमः। ॐ वामधे नमः। ॐ अधिष्ठानाय नमः। ॐ अप्रमत्ताय नमः। ॐ प्रतिष्ठाय नमः। ॐ स्कन्दाय नमः। ॐ स्कन्दधराय नमः। ईश्वराय नमः। ॐ अनुकूलाय नमः। ॐ सुनाव्रताय नमः। ॐ पद्मिने नमः। ॐ पद्मवीक्षणाय नमः। ॐ पद्मनाभाय नमः। ॐ रुद्राक्षाय नमः। ॐ देवाय नमः। ॐ श्रीगर्भाय नमः। ॐ परमेश्वराय नमः। ॐ करणाय नमः। ॐ कारणाय नमः। ॐ कर्त्रे नमः। ॐ विकर्त्रे नमः। ॐ गहनाय नमः। ॐ गुहाय नमः। ॐ व्यवसायाय नमः। ॐ व्यवस्थानाय नमः। ॐ संस्थानाय नमः। ओम स्थानदाय नमः, ओम ध्रुवाय नमः, ओम वरदे नमः, ओम परमस्पृशाय नमः, ओम तुष्टाय नमः, हृदये नमः, ओम शत्राय नमः, ओम सदामदे नमः, ओम सर्वदर्शिने नमः, मुक्तात्मने नमः, ओम सर्वज्ञाय नमः, ओम ज्ञानाय नमः, ओम ज्ञानाय उत्तमाय नमः, ओम सुप्रदाय नमः, ओम सुमुखाय नमः, ओम विदारणाय नमः, ओम स्वापनाय नमः, ओम शोभषाय नमः, ओम व्यापिने नमः, ओम नैकात्मने नमः। शुभ्रवस्त्रोत्तरीया या लक्ष्मी दिव्यरूपे मणिगणखचिता स्नापिता हेमकुम्भैः सा नित्यं पद्महस्ता वसतु मम गृहे सर्वमांगल्ययुक्ता। अद्वितीय भक्ति है आप सब भक्तों का और संकल्प पूरा हुआ कि 100 प्रेम से बोलो। ओम व्योमध्वस्ताय नमः, ओम पंचव्योमपदासुताय नमः, ओम अच्युताय नमः, ओम व्योमनालयाय नमः, ओम परमानंदरूपिणे नमः, ओम नित्यशुद्धाय नमः, ओम नित्यप्रदाय नमः, ओम निर्विकाराय नमः, ओम वृक्षाय नमः, ओम ज्ञानशक्तये नमः, ओम कर्तृशक्तये नमः, ओम भोगशक्तये नमः, ओम शिखावहाय नमः, ओम स्नेहभासाय नमः, वैष्णव्यै नमः, ओम व्यक्ताय नमः, ओम विश्वानंदाय नमः, ओम विकासिन्यै नमः, ओम शक्तये नमः, ओम विभिन्नसर्वात्मये नमः, ओम समुद्रप्रदोषाय नमः, ओम मूर्त्यै नमः, ओम सनातन्यै नमः, ओम हार्द्यै नमः, ओम निस्तरंगाय नमः, ओम निरामयाय नमः, ओम ज्ञानज्ञेयाय नमः, ओम ज्ञानगम्याय नमः, ओम ज्ञानज्ञेय विकासाय नमः, ओम ससतसत्याय नमः, ओम गहनाय नमः, ओम निष्कर्माशय नमः, काय नमः, ओम निराधाराय नमः, ओम निःसंकल्पाय नमः, ओम निराश्रयाय नमः, ओम असंकर्याय नमः, ओम शांताय नमः, ओम शाश्वताय नमः, ओम भासुर्याय नमः, ओम स्थिराय नमः, ओम नारायणः प्रियता न मम। ऐसे ऐसे।